जय जय श्री सुदर्शना, दिस इज श्री देशिक मंगलम स्टेप वन। श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि। श्रीमल्लक्ष्मण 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 योगींद्र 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 सिद्धांत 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 विजयध्वजं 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 विश्वामित्र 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 कुलोद्भूतं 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 वरदार्यं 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 अहं भजे अहं भजे अहं भजे सर्वतंत्र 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 स्वतंत्राय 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 सिंहाय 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 कविवादिनां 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 वेदांताचार्य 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 वर्याय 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 वेंकटेशाय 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 मंगलम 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 नभस्यमासी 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 श्रोणायां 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 अवतीर्णाय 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 सूरये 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 विश्वामित्रान्वयायास्तु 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 वेंकटेशाय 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 मंगलम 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 पिता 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 यस्यानंतसूरिहि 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 पुंडरीकाक्ष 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 यज्वनः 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 पौत्रो यः पौत्रो यः पौत्रो यः तनयः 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 तोतारम्भायास्तस्य तोतारम्भायास्तस्य
तोतारम्भायास्तस्य मंगलम मंगलम मंगलम। वेङ्कटेशावतारोऽयम् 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 तद्घण्टां शोथवा तद्घण्टां शोथवा तद्घण्टां शोथवा भवेत् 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 यतीन्द्रां शोथवेत्येवं यतीन्द्रां शोथवेत्येवं यतीन्द्रां शोथवेत्येवं वितर्क्यायास्तु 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 मंगलम मंगलम मंगलम। श्रीभाष्यकारः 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 पन्थानं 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 आत्मना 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 दर्शितं पुनः दर्शितं पुनः दर्शितं पुनः उद्धर्तुमागतः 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 नूनं नूनं नूनम् इत्युक्तायास्तु मङ्गलम् इत्युक्तायास्तु मङ्गलम् इत्युक्तायास्तु मङ्गलम् यो बाल्ये यो बाल्ये यो बाल्ये वरदार्यस्य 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 प्राचार्यस्य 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 परां दयां परां दयां परां दयां अवाप्यवृद्धिम् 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 गमितः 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 तस्मै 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 योग्याय मङ्गलम् योग्याय मङ्गलम् योग्याय मङ्गलम् रामानुजार्यात् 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 आत्रेयात् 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 मातुलात् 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 सकलाः कलाः सकलाः कलाः सकलाः कलाः अवाप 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 विंशत्यब्दे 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 यस्तस्मै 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 प्राज्ञाय मङ्गलम् प्राज्ञाय मङ्गलम् प्राज्ञाय मङ्गलम् श्रुतप्रकाशिका श्रुतप्रकाशिका श्रुतप्रकाशिका
भूमौ येनादौ परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मंगलम् सांस्कृतिभिः द्रामिडीभिः बह्वीभिः कृतिभिर्जनान् यस्सं उज्जीवयामास तस्मै सेव्याय मंगलम् यख्याति लाभपूजासु विमुखो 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 वैष्णवे जने क्रयणीय दशां प्राप्तः तस्मै भव्याय मंगलम् यस्मादेव मया सर्वं शास्त्रमग्राहि नान्यतः तस्मै वेङ्कटनाथाय मम नाथाय मंगलम् पित्रे पित्रे
पित्रे ब्रह्मोपदेष्ट्रे मे ब्रह्मोपदेष्ट्रे मे ब्रह्मोपदेष्ट्रे मे गुरवे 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 दैवताय च दैवताय च दैवताय च प्राप्याय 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 प्रापकायास्तु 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 वेंकटेशाय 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 मंगलम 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 यः कृतम यः कृतम यः कृतम वरदार्येन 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 वेदांताचार्य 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 मंगलम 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 आशास्ते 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 अनुदिनं सोपि अनुदिनं सोपि अनुदिनं सोपि भवेत् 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 मंगलभाजनम् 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 भात्रपदमासगत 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 विष्णु विमलर्क्षे विष्णु विमलर्क्षे विष्णु विमलर्क्षे वेंकटमहीद्रपति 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 तीर्थदिनभूते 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 प्रादुरभवज्जगति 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 दैत्यरिपुघण्टा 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 हन्त कवितार्किक हन्त कवितार्किक हन्त कवितार्किक मृहेन्द्रगुरुमूर्त्या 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 सशङ्खचक्रलाञ्छनः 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 सदूर्ध्वपुण्ड्रमण्डितः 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 सकण्ठलग्नसत्तुलस्य नर्घ सकण्ठलग्नसत्तुलस्य नर्घ सकण्ठलग्नसत्तुलस्य नर्घ
पद्ममालिकः सीतान्तरीयसूत्तरीय यज्ञसूत्रशोभितः ममाविरस्तु मानसे गुरुस्सवेङ्कटेश्वरः अनन्तसूरी सूनवेभिनन्द्यमान वैभवात् दिगन्तवादिहंस जैत्रकालमेघ देशिकात् उपात्त सर्वशासनाय हन्त वर्ष विंशतौ पुनः पुनः नमस्क्रियास्तु वेङ्कटेशसूरये वेङ्कटेशसूरये कवितार्किककलभव्रज कबलीकृतसिंहम् कबलीकृतसिंहम् कमलापतिकरुणारस परिवर्धितबोधम् यतिनायकपदपङ्कज युगलीपरतन्त्रम् भजमानस बुधवेङ्कटपति
देशिकमानिशम् कलये सततम् करुणाजलधिम् करुणाविषयम् कमलाधिपतेः कलिवैरी षटारी वचोरसिकं कवितार्किके केसरी सूरिगुरुं गुरौवादिहंसाम्बुद आचार्यशिष्ये जनाभक्तिहीना यतीन्द्राप्रिया विष्णु कारुण्यदूराः कुतो मुक्तिवार्ताहि तादृक्विधानां वेदे संजात खेदे मुनिजनवचने प्राप्त नित्यावमाने संकीर्णे सर्ववर्णे सति तदनुगुणे निष्प्रमाणे पुराणे मायावादे समोदे
काली कालुष वशात, काली कालुष वशात, काली कालुष वशात, शून्यवादे विवादे, शून्यवादे विवादे, शून्यवादे विवादे, धर्मत्राणाययो भूत, धर्मत्राणाययो भूत, धर्मत्राणाययो भूत, स जयति भगवान, स जयति भगवान, स जयति भगवान, विष्णुघण्टावतारः, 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 कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वाजित्पिपशिरोभङ्गः पञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यः चिरं विजयतां भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।